सर्वत्र नाम संकर्तन गोविंद गोविंद इति श्रीमाधवाय नम श्रीमद्भगवत महापुराण नवमस्कंद अथ एकाशोध्याय श्रीशुक उच भगवान् आत्मनात्मानं राम उत्तमकल्पकैः सर्वदेवमयं देवम् एजाचार्यवान्मकैः होत्रे अदधात् दिशं प्राचीं ब्रह्मणि दक्षिणां प्रभुः अद्भर्यवे प्रतीचीं च उदीचीं सामघाय सग आचार्याय ददौ शेषां यावती भोस्तदन्तरा मन्यमान इधं कृत्स्नं ब्राह्मणोर्हति निःस्पृहग ययं तदलङ्कार वासोभ्यामवशेषितः तथा राज्ञपि वै देहि सौमङ्गल्यावशेषिता ते तु ब्रह्मण्यदेवस्य वात्सल्यं वीक्ष्य प्रीतः क्लिन्नधियस्तस्मै प्रत्यर्प्येदम् बभाशिरे अप्रतं नस्त्वया किं नो भगवन् भुवनेश्वर इन्नोऽन्तर्हृदयं विश्य तमोहंसि स्वरोचिषा नमो ब्रह्मण्यदेवाय रामाय कुण्टं येधसे उत्तमश्लोकधुर्याय न्यस्तदण्डार्पिताङ्घ्रये कदाचिलों कजिग्यासु हो गोडो रात्रियां मलक्षित गए चरण वाचोश्रो नोद्रामो मुद्दिश्य कस्य चिते नागं बिभर्मि त्वां दुष्टाम् असतिं प्रवेष्मघां स्त्रीलोभी बिभ्रूयाद् सीतां रामो नागं भजे पुनः इति लोकाद् बहुमुखाद् दुराराध्याद् संवितः पत्न्या भीतेन सा त्यक्ता प्राप्ता प्राचेतसाश्रमम् अन्तर्वज्ञागते काले यमौ सा सुषुवे सुतौ कुशो लव इति ख्यातौ तयोश्चक्रे क्रियामुनिः अङ्गदश्चित्रकेतुश्च लक्ष्मणस्यात्मजौ स्मृतौ दक्षः भरतस्य महीपते सुबाहुश्रुतसेनश्च शत्रुघ्न से बभूवतु गंधर्वान्कोटिशो जग्नी भरत विजये दिशा तदीय धनमाननीय गे नवेदयत शत्रुघ्नश मधु पुत्रवण नाम राक्षसम हवा मधुवनी चक्री मथुरा मुनौ निक्षिप्य तनयो सीताद्रा विवासीता ध्यां रामचरण विवरम प्रविवेश

समावह अपीश्वराणां किमुत ग्राम्यस्य गृहचेतसः तत ऊर्ध्वं ब्रह्मचर्यं धारयन्नजुहोत् प्रभुः त्रयोदशाब्दसाहस्रम् अग्निहोत्रमखण्डितं स्मरतां हृदि विन्यस्य विद्धं दण्डककण्टकैः स्वपादपल्लवं राम आत्मज्योतिरघाततः नेदं यशो रघुपते सुरयाञ्चयात् यात लीलातनोरधिकसाम्यविमुक्तधाम्नः रक्षोवधो जलधिबन्धनमस्त्रपूगैः किं तस्य शत्रुहनने कपयः यस्यामलं नृपसदस्सु यशोऽधुनापि गायन्त्यघग्नमृषयो दिगिभेन्दरपट्टं तं नाकपालवसुपालकिरीटजुष्ट पादाम्बुजं रघुपतिं शरणं प्रपद्ये स यैः स्पृष्टोऽपि वा कोसलास्तेययोस्थानं यत्र गच्छन्ति योगिनः पुरुषो रामचरितं श्रवणैर्मुपधारयन् आन्द्रुशंस्य परो राजन् कर्मभन्धैर्विमुच्यते राजोवाच कथं स भगवान् रामो भ्रातॄन् वा स्वयमात्मनः तस्मिन् वा तेन्ववर्तन्त प्रजाः पौराश्च ईश्वरे अता वाच अतादिशद्दिग्विजये भ्रातॄन्स्त्रिभुवनेश्वरः आत्मानं दर्शयन् स्वानां पुरीमैक्षतसानुगः आसीक्तमार्गां गन्धोदैः करिणां मदशीकरैः स्वामिनं प्राप्तमालोक्य मत्तां वासुतरां इव प्रसादगोपुरसपाचैत्यदेवगृहादिषु विन्यस्त हेमकलशैः मण्डिताम् मण्डितां पूगैर्सौरुन्धैरंभाभिः पट्टिकाभिर्सुवाससाम् आदर्शैरंशुकैर्सृग्भिः कृतकौतुकतोरणाम् ताम् उपेयुस्तत्र तत्र पौरार्हण पाणयः आशिषो युयुजुर्देव पाहि मां प्राप्त योद्धृतां ततः प्रजा वीक्ष्य पतिं चिरागतं नराः आरुह्य अतृप्तनेत्राः कुसुमैरवाकिरन् अत प्रविष्ट स्वगृहं जुष्टं स्वैः पूर्वराजभिः अनन्ता किल गोषाढ्यम् अनर्घ्योरुपरिच्छधं विद्रुमोदुम्बरद्वारैः वैधूर्यस्तम्बपङ्क्तिभिः स्थलैर्मारकथैस्वच्छैः चित्रसृग्भिः पट्टिकाभिः वासो मणिगणांशुकैः मुक्ताबलैश्चिद् उल्लासैः कान्तकामोपपत्तिभिः धूपदीपैः सुरभिभिः मण्डितं पुष्पमण्डनैः स्त्रीपुम्भिस्सुरसङ्काशैः जुष्टम् भूषणभूषणैः भूशन तस्मिन् स भगवान् है स्नित्या प्रिये श्रेया रेमी स्वारा मधीरा नाम ऋषभसी तया किले बुबुजे चयता कालम कामान धर्ममा पीतयन वर्षभुकान बहुन्रु ओम इति महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे श्रीरामोपाख्याने एकादशोऽध्यायः ॐ सर्वत्र गोविन्दनामसंकीर्तनं गोविन्द गोविन्द सर्वत्र गोविंदनाम संकर्तन गोविंद गोविंद ओम ओं श्रीमाधवाय नम श्रीमद्भागवत महापुराण नवम स्कंद अत द्वादोध्याय श्रीशुक उच कस्मात्षदु नभ पुंडरी को तत्तत पुत्र है शे मधन वा है देवानी कस ततोनी है पारी यात्रो तत्तत है ततो भलस तलस तस्मादे वज्रनाभोर है कघनस तत्सुतस तस्मादे है योगाचार्यस्तु हिण्यनाध हे शिष्य कौसल्याध्यात्म याज्ञवल्योध्यगात योगषि हृदय यो ग्रंथिभेदक पुष्यो हिरण्यनाभस्य सुदर्शनो सुदर्शनोऽताग्निवर्णः शीघ्रस्तस्य मरुःसुतः वास्ते योगसिद्धः कलापग्राममाश्रितः कलेरन्ते सूर्यवंशं नष्टं भावयिता पुनः तस्माद् प्रसुष्टस्तस्य संदिष्टस्याप्यमर्शनः महस्वान्सत्सुतस्तस्माद् विश्वसाहून वज्ञायतः ततः प्रसेन जितस्माद् दक्षको भगिता पुनः ततो ब्रह्मद्वलो यस्तु पित्रा ते समरे हत है ये ते हेक्ष्वाकु भूपाला अतिता श्रुण्वना गतान बलस्य भविता पुत्रो नाम बृहद्रण है उरुक्रियस्ततस्तस्य वत्स भविष्यति प्रतिव्योमस्ततो भानुः दिवाको वाहिनी पतिः सह वीरो बृहदश्वोत भानुमान प्रती काश वो भानुमत है सु प्रती को तत्त्सुत है भविता मरुधे वो त है सुनक्षत्रो त पुष्कर है तस्यां तरिक्षस त पुत्र है सुतपास त धमित्रज्जिते भविता ततः तस्मात् चाक्योत्तशुद्धोऽधो लाङ्गलस्तत्सुतस्मृतः ततः प्रसेन जितस्मात् क्षुद्रको भविता ततः रणको भविता तस्मात् सुरतस्तनयस्ततः सुमित्रो नाम निष्टान्त एते भार्गद्भलान्वयाः इक्ष्वा को वंशः भविष्यति सुम्रा तो भविष्य यतस्त प्राप्य ओम इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कंधे इक्ष्वाकुवंशवर्णनं नाम अध्यायः ॐ सर्वत्र गोविन्दनाम गोविन्द गोविन्द